नम इरिण्याय च प्रपच्छाय च नमः किगंसिलाय च क्षयणाय च नमः कपत्तिने च पुलस्तजे च नमो गोष्ट्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गौहरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागं सव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्म्याय च नमः पर्ण्याय च पर्णसज्जाय च नमो अपगुरमणाय च विघ्नते च नमः अखीदते च प्रखीदते च नमो वः किरिकेभ्यो देवानागं हृदयोभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः